हरि ओम ओम श्री गुरुभ्यो नमः ओम नमो भगवते वासुदेवाय श्रीमद्भागवतम द्वितीय स्कन्थ अथ चतुर्थोध्यय सुदवज वैयासकेदिदिवजस्तत्व निश्चयमात्मन उपधार्यमदिम कृष्णे अवतरे यस्सदिम व्यताद आत्मजाया सुधाकार पशु द्रविण बन्धुषु राजे चाविकले नित्यं विरूढां मम धां जहौ पप्रच्छ चे ममेवार्थं यन्मां पृच्छद सत्तमा कृष्णानुभावश्रवणे श्रद्धधानो म कामना संस्थां विज्ञाय संयस्य कर्म त्रैवर्गिकं च यत् वासुदेवे भगवति आत्मभावं दृढं गद राजो समीचीनं वजो ब्रक्मन् सर्वज्ञस्य तवानक तमो विशीर्यते मह्यं हरे कथयद खत कथां भूय एव विवत्सामि भगवानात्ममायया यथेदं सृजदे विश्वं दुर्विभाव्यम् अधीश्वरी यथा गोपा यदि विभुर्यथा संयच्छदे पुन यां यां शक्तिमुपासृत्य पुरुः शक्ति परः पुमान् आत्मानं क्रीडयन् क्रीडन् करोति विगरोधि चां नूनं भगवतो ब्रक्मन् हरेरद्भुतकर्मणा दुर्विभाव्यमिवा भाधि कविभिश्चाभिचेष्टितम् यथा गुणांस्तु प्रकृतिर्युगपत्क्रमशोऽपि वा विभक्तिभूरिशस्त्वेग कुर्वन् कर्माणि जन्मभि विजिकित्सिदमे तन्मे ब्रवीदु भखवान् यथा शाब्दे ब्रह्मणि निष्णाद परसिंश्च भवान् खलु सुदवज इत्युवा मन्त्रितो राज्ञुणानुकथने हरिहृषिकेशमनुस्मृत्य क्तुं प्रजक्रमे श्रीसुगौवाजा नमः परस्मै पुरुषाय भूयसे सदुद्भवस्थाननिरोधलीलया गृहीदशक्तित्रयाय देहिनाम् अन्धर्भवायानुबलक्ष्यवर्त्मने भूयो नमः सदृजिनच्चिदे सदाम् असम्भवायखिलसत्त्वमूर्तये पुंसां पुनः पारमहंस्य आश्रमे व्यवस्थितानाम् अनुमृग्यदाशुषे नमो नमस्ते स्तृषभाय सात्वदां विधूरकाष्ठाय मुहुः कुयोगिनां निरस्तसाम्यातिशयेन राधसा स्वधा मणिब्रक्मणिरंस्यदे नमः यत्कीर्तनं यत् स्मरणं यदीक्षणं यत यद्बन्दनं यच्छ्रवणं यदर्घणं लोकस्य सद्यो विथुनोदिकल्मषं तस्मै सुभद्रस्रवसे नमो नमः विजक्षणा यच्छरणोपसादनात् सङ्खं भयदोन्दरात्मना विन्दन्ति हि ब्रह्मगदिं गदक्रमास्तस्मै सुभद्रस्रवसे नमो नमः तपश्चिनो दानपराय नो मनश्शिनो मन्त्रविदः सुमङ्गला क्षेमन्न विन्दन्ति विना यदर्पणं तस्मै सुभद्रस्रवसे नमो नमः किरा दहूणान्द्रपुलिन्द पुल्कसा आभीरगङ्गा यवनाकसादया एने च पाभा यदुपाश्रयाश्रया श्रुध्यन्ति तस्मै प्रभविष्णवे नमः स एष आत्मात्मवथा मधीश्वर स्त्रीस्त्रयीमयो धर्ममयस्तपोमय गदव्यळीकैर् अजशङ्कराधिभिर्पिदर्क्यलिङ्गो भगवान् प्रसीदताम् श्रियः पदिर्यज्ञपदि प्रजापदिर्धियां पदिर्लोकपदिर्धरापदि पदिर्गदिच्छान्दग प्रसीदतां मे भगवान् सतां पदि तया तियानुपश्यन्ति हि तत्त्वमात्मना वदन्ति चैदत्कवयो यथा रुजं समे मुकुन्दो भगवान् प्रसीदताम् प्रचोदिता येन पुरा सरस्वती विदन्यताजस्य सदीं स्मृतिं सतीं स्मृतिं हृदि स्वलक्षणा प्रादुरभूत् किल स्यत समे ऋषीणा मृषभः प्रसीदताम् इमा पुरो विभूर्निर्माय शेदे यदमूषु पूरुष भुङ्क्ते गुणान् षोडश शा, षोडशात्मक सोलं कृषिष्ट भगवान् भजांसि नमस्तस्मै भगवते वासुदेवाय वेधसे बभुज्ञानमयं सौम्या यन्मुखां बुरुहासवं नारदाय ददेवात्मभूराजन् नारदाय विभृच्छदेगर्भोऽभ्यधात् वेदगर्ब। साक्षात् यदाह हरिरात्मनः श्रीहरये नम इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे चतुर्थोऽध्यायां सर्वत्र गोविन्दनामसङ्गीर्तनं गोविन्द गोविन्द हरि ओम्